श्री गणेशाय नमः। अथ देवी कूष्माण्डा स्तोत्रम्। या देवी सर्वभूतेषु कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गात्रिनेत्रां कमण्डलुचापबाणपद्मसुधा कलशचक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्यानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदां कूष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहं। या देवी सर्वभूतेषु कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गात्रिनेत्रां कमण्डलुचापबाणपद्मसुधा कलशचक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्यानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदां कूष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री
जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम् त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम् या देवी सर्वभूतेषु कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गात्रिनेत्रां कमण्डलुचापबाणपद्मसुधा कलशचक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदां कूष्माण्डे प्रणमाम्यहम् जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम् त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम् या देवी सर्वभूतेषु कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गात्रिनेत्रां कमण्डलुचापबाणपद्मसुधा कलशचक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि
दारिद्र्यादिविनाशिनी जयदा धनदां कूष्माण्डे प्रणमाम्यहम् जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम् त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम् या देवी सर्वभूतेषु कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गात्रिनेत्रां कमण्डलुचापबाणपद्मसुधा कलशचक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदां कूष्माण्डे प्रणमाम्यहम् जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम् त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम् या देवी सर्वभूतेषु कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गात्रिनेत्रां कमण्डलुचापबाणपद्मसुधा कलशचक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां
कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदां कूष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहं या देवी सर्वभूतेषु कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गात्रिनेत्रां कमण्डलुचापबाणपद्मसुधा कलशचक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्यानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदां कूष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहं या देवी सर्वभूतेषु कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गात्रिनेत्रां कमण्डलुचापबाणपद्मसुधा कलशचक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्यानालङ्कारभूषितां मञ्जीरहारकेयूर
किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदां कूष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहं या देवी सर्वभूतेषु कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गात्रिनेत्रां कमण्डलुचापबाणपद्मसुधा कलशचक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदां कूष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहं या देवी सर्वभूतेषु कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गात्रिनेत्रां कमण्डलुचापबाणपद्मसुधा कलशचक्रगदाजपवटीधरां
पटाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदां कूष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहं या देवी सर्वभूतेषु कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गात्रिनेत्रां कमण्डलुचापबाणपद्मसुधा कलशचक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदां कूष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्